शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे पञ्चदशोऽध्यायः। मैत्रेय उवाच प्राजापत्यं तु तत् तेजः परतेजः हनं दितिः दधार वर्षाणि शतं शङ्कमाना सुर अर्दनात् लोके तेन हत आलोके लोकपाला हत ओजसः न्यवेदयन् विश्वसृजे ध्वान्त व्यतिकरं दिशां देवा ऊचुः तम एतद् विभो वेत्थ संविघ्ना यद्वयं भृशं न हि अव्यक्तं भगवतः कालेन अस्पृष्टवर्त्मनः देवदेव जगद्धातः लोकनाथ शिखामणे परेषाम् अपरेषां त्वं भूतानाम् असि भाववित् नमो विज्ञानवीर्याय माययेदम् उपेयुषे गृहीत गुणभेदाय नमस्ते अव्यक्तयोनये ये त्वा अनन्येन भावेन भावयन्ति आत्मभावनम् आत्मनि प्रोतभुवनं परं सद् असद् आत्मकं तेषां सुपक्वयोगानां जितश्वास इन्द्रिय आत्मनां लब्धयुष्मत् प्रसादानां न कुतश्चित् पराभवः यस्य वाचा प्रजाः सर्वा गावः तन्त्या इव यन्त्रिताः हरन्ति बलिम् आयत्ताः तस्मै मुख्याय ते नमः सत्वं विधत्स्व शं भूमन् तमसा लुप्तकर्मणाम् अदभ्रदयया दृष्ट्या आपन्नान् अर्हसि ईक्षितुम् येष देव दितेः गर्भ ओजः काश्यपम् अर्पितम् दिशः तिमिरयन् सर्वा वर्धते अग्निः इव एधसि मैत्रेय उवाच स प्रहस्य महाबाहो भगवान् शब्दगोचरः प्रत्याचष्ट आत्मभूः देवान्
प्रीणन् रुचिरया गिरा ब्रह्मोवाच मानसा मे सुता युष्मत् पूर्वजाः सनकादयः चेरुः विहाय स लोकान् लोकेषु विगतस्पृहाः त एकदा भगवतो वैकुण्ठस्य अमलात्मनः ययुः वैकुण्ठनिलयं सर्वलोकनमस्कृतं वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयः ये अनिमित्तनिमित्तेन धर्मेण आराधयन् हरिं यत्र च आद्यः पुमान् आस्ते भगवान् शब्दगोचरः सत्वं विष्टभ्य विरजं स्वानां नो मृडयन् वृषः यत्र नैश्रेयसं नाम वनं कामदुघैः द्रुमैः सर्वऋतुः श्रीभिः विभ्राजत् कैवल्यम् इव मूर्तिमत् वैमानिकाः सललनाः चरितानि यत्र गायन्ति लोकशमलक्षपणानि भर्तुः अन्तर्जले अनुविकसन् मधु माधवीनां गन्धेन खण्डितधियः अपि अनिलं क्षिपन्तः पारावत अन्यभृतसारस चक्रवाकदात्यूह हंस शुक तित्तिरि बर्हिणां यः कोलाहलो विरमते अचिरमात्रम् उच्चैः भृङ्गाधिपे हरिकथाम् इव गायमाने मन्दार कुन्द कुरब उत्पल चम्पक अर्ण पुन्नाग नाग बकुल अम्बुज पारिजाताः गन्धे अर्चिते तुलसिका आभरणेन तस्य यस्मिन् तपः सुमनसो बहु मानयन्ति यत्सङ्कुलं हरिपद आनतिमात्र दृष्टैः वैदूर्य मारकत हेममयैः विमानैः येषां बृहत् कटितटाः स्मितशोभिमुख्यः कृष्ण आत्मनां न रज आदधुः उत्स्मय आद्यैः श्रीरूपिणी क्वणयति चरणारविन्दं लीला अम्बुजेन हरिसद्मनि मुक्तदोषा संलक्ष्यते फटिक कुड्य उपेतहेम्नि सम्मार्जतीव यद् अनुग्रहणे अन्ययत्नः वापीषु विद्रुम तटासु अमल अमृत अप्सु प्रेष्यन्ति अन्विता निजवने तुलसीभिः ईशम् अभ्यर्चति सु अलकम् उन्नसम् ईक्ष्य वक्त्रम् उच्छेषितं भगवता इति अमत अङ्ग यत् श्रीः यत् न व्रजन्ति अघ अभिधः रचन अनुवादात् शृण्वन्ति ये अन्यविषयाः कुकथा मतिघ्नीः याः तु श्रुता हतभगैः नृभिः आत्तसाराः तान् क्षिपन्ति अशरणेषु तमः सुहन्त
ये अभ्यर्थिताम् अपि च नो नृगतिं प्रपन्ना ज्ञानं च तत्त्वविषयं सहधर्मयत्र न आराधनं भगवतो वितरन्ति अमुष्य सम्मोहिता विततया बत मायया ते यच्च व्रजन्ति अनिमिषां वृषभ अनुवृत्त्या दूरे यमा हि उपरि नः स्पृहणीयशीलाः भर्तुः मिथ सुयशसः कथन अनुराग वैक्लव्य बाष्पकलया पुलकीकृत अङ्गाः तद् विश्वगुरु अधिकृतं भुवन एकवन्द्यं दिव्यं विचित्र विबुध अग्र्य विमान शोचिः आपुः परां मुदम् अपूर्वम् उपेत्य योगमाया बलेन मुनयः तद् अथो विकुण्ठं तस्मिन् अतीत्य मुनयः षड् असज्जमानाः कक्षाः समानवयसौ अथ सप्तमायां देवौ अचक्षत गृहीत गदौ पर अर्ध्यकेयूर कुण्डल किरीट विटङ्क वेषौ मत्त द्विरेफ वणमालिकया निवीतौ विन्यस्तया असित चतुष्टय बाहुमध्ये वक्त्रं भ्रुवा कुटिलया स्फुट निर्गमाभ्यां रक्त ईक्षणेन च मनाक् रभसं दधानौ द्वारि एतयोः निर्विविशुः मिषतः अपृष्ट्वा पूर्वा यथा पुरट वज्रकपाटिकायाः सर्वत्र ते अविषमया मुनयः स्वदृष्ट्या ये सञ्चरन्ति अविहता विगता अभिशङ्काः तान् वीक्ष्य वातरशनान् चतुरः कुमारान् वृद्धान् दशार्धवयसो विदित आत्मतत्त्वान् वेत्रेण च अस्खलयताम् अतदर्हणान्तौ तेजो विहस्य भगवत् प्रतिकूलशीलौ ताभ्यां मिषत् स्वनिमिषेषु निषिध्यमानाः सुअर्हत्तमा हि अपि हरेः प्रतिहारपाभ्याम् ऊचुः सुहृत्तम दिदृक्षित भङ्गईषत् कामानुजेन सहसात उपप्लुताक्षाः मुनय ऊचुः को वाम् इहैत्य भगवत्परिचर्यया उच्चैः तद्धर्मिणां निवसतां विषमः स्वभावः तस्मिन् प्रशान्तपुरुषे गतविग्रहे वां को वा आत्मवत् कुहकयोः परिशङ्कनीयः न हि अन्तरं भगवती इह समस्तकुक्षौ आत्मानम् आत्मनि नभो नभसि इव धीराः पश्यन्ति यत्र युवयोः सुरलिङ्गिनोः किं व्युत्पादितं हि उदरभेदि भयं यतः अस्य तद्वाम् अमुष्य परमस्य विकुण्ठभर्तुः कर्तुं प्रकृष्टम् इह धीमहि मन्दधीभ्यां लोकान् इतः व्रजतम् अन्तर्भावदृष्ट्या पापीयसः त्रय इमे रिपवः अस्य यत्र तेषाम् इति ईरितम् उभौ अवधार्य घोरं
तं ब्रह्मदण्डम् अनिवारणम् अस्त्रपूगैः सद्यो हरेः अनुचरौ उरु बिभ्यतः तत् पादग्रहौ अपतताम् अतिकातरेण भूयाद् अघोनि भगवद्भिः अकारिदण्डः यो नौ हरेत सुरहेळनम् अपि अशेषम् मा वो अनुतापकलया भगवत्स्मृतिघ्नः मोहो भवेद् इह तु नौ व्रजतः अधः अधः एवं तदा एव भगवान् अरविन्दनाभः स्वानां विबुध्य सद् अतिक्रमम् आर्यहृद्यः तस्मिन् ययौ परमहंस महामुनीनाम् अन्वेषणीय चरणौ चलयन् सह श्रीः तं तु आगतं प्रतिहृत औपयिकं स्वपुंभिः ते अचक्षत अक्षविषयं स्वसमाधिभाग्यं हंसश्रियः व्यजनयोः शिववायुलोलत् शुभ्र आतपत्र शशिकेसरशीकर अम्बुं कृत्स्नप्रसादसुमुखं स्पृहणीयधाम स्नेह अवलोककलया हृदि संस्पृशन्तं श्यामे पृथौ उरसि शोभितया श्रिया स्वः चूडामणिं सुभगयन्तम् इव आत्मधिष्ण्यं पीत अंशुके पृथु नितम्बिनि विस्फुरन्त्या काञ्च्यालिभिः विरुतया वनमालया च वल्गुप्रकोष्ठवलयं विनतासुत अंसे विन्यस्त हस्तम् इतरेण धुनानम् अब्जं विद्युत्क्षिपन् मकरकुण्डलमण्डन अर्ह गण्डस्थल उन्नसमुखं मणिमत्किरीटं दोर्दण्ड षण्डविवरे हरता परार्ध्यहारेण कन्धरगतेन च कौस्तुभेन अत्र उपसृष्टम् इति च उत्स्मितम् इन्दिरायाः स्वानां धिया विरचितं बहु सौष्ठव आढ्यं मह्यं भवस्य भवतां च भजन्तम् अङ्गं नेमुः निरीक्ष्य न वितृप्त दृशः मुदा कैः तस्य अरविन्दनयनस्य पदारविन्दकिञ्जल्क मिश्रतुलसी मकरन्दवायुः अन्तर्गतः स्वविवरेण चकार तेषां संक्षोभम् अक्षरजुषाम् अपि चित्ततन्वोः ते वा अमुष्य वदन असित पद्मकोशम् उद्वीक्ष्य सुन्दरतर अधर कुन्दहासं लब्ध आशिषः पुनः अवेक्ष्य तदीयम् अङ्घ्रि द्वन्द्वं नख अरुण मणिश्रयणं निदध्युः पुंसां गतिं मृगयताम् इह योगमार्गैः ध्यान आस्पदं बहुमतं नयन अभिरामं पौंस्नं वपुः दर्शयानम् अनन्यसिद्धैः औत्पत्तिकैः समगृणन् युतमष्टभोगैः कुमारा ऊचुः यः अन्तर्हितः हृदि गतः अपि दुरात्मनां त्वं सः अद्य एव नो नयनमूलम् अनन्तराद्धः यर्हि एव
कर्णविवरेण गुहां गतो नः पित्र अणुवर्णितरः भवद् उद्भवेन तं त्वां विदाम भगवन् परमात्मतत्त्वं सत्त्वेन सम्प्रति रतिं रचयन्तं येषां यत्ते अनुतापविदितैः दृढभक्तियोगैः उद्ग्रन्थयो हृदि विदुः मुनयः विरागाः न आत्यन्तिकं विगणयन्ति अपि ते प्रसादं किं तु अन्यत् अर्पितभयं भ्रुव उन्नयैः ते ये अङ्ग त्वद् अङ्घ्रिशरणा भवतः कथायाः कीर्तन्य तीर्थयशसः कुशला रसज्ञाः कामं भवः स्ववृजिनैः निरयेषु नः तात चेतः अलिवत् यदि नु ते पदयः रमेत वाचः च नः तुलसीवत् यदि ते अङ्घ्रिशोभाः पूर्येत ते गुणगणैः यदि कर्णरन्ध्रः प्रादुः चकर्थ यदिदं पुरुहूतरूपं तेनेश निर्वृतिम् अवापुः अलं दृशो नः तस्मा इदं भगवते नम इद्विधेम यः अनात्मनां दुरुदयो भगवान् प्रतीतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे जयविजययोः सनकादिशापो नाम पञ्चदशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे पञ्चदशोऽध्यायः। मैत्रेय उवाच प्राजापत्यं तु तत्तेजः परतेजोहनं दितिः दधार वर्षाणि शतं शङ्कमानासुरार्दनात् लोके तेन हता लोके लोकपाला हतौजसः न्यवेदयन् विश्वसृजे ध्वान्तव्यतिकरं दिशां देवा ऊचुः तमयेतद्विभो वेत्थ संविघ्ना यद्वयं भृशं न ह्यव्यक्तं भगवतः कालेन स्पृष्टवर्त्मनः देवदेव जगद्धातर्लोकनाथ शिखामणे परेषामपरेषां त्वं भूतानामसि भाववित् नमो विज्ञानवीर्याय माययेदम् उपेयुषे गृहीतगुणभेदाय नमस्ते व्यक्तयोनये ये त्वानन्येन भावेन भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनं परं सदसदात्मकं तेषां सुपक्वयोगानां जितश्वासेन्द्रियात्मनां लुब्धयुष्मत्प्रसादानां न कुतश्चित् पराभवः यस्य वाचा प्रजाः सर्वा गावस्तन्त्येव यन्त्रिताः हरन्ति बलिमायत्तास्तस्मै मुख्याय ते नमः सत्वं विधत्स्वशं भूमंस्तमसा लुप्तकर्मणाम् अदभ्रदयया दृष्ट्या आपन्नानर्हसीक्षितुं
येष देवदितेर्गर्भ ओजकाश्यपमर्पितं दिशस्तिमिरयन् सर्वा वर्धतेऽग्निरिवैधसी। मैत्रेय उवाच सप्रहस्य महाबाहो भगवान् शब्दगोचरः प्रत्याचष्टात्मभूर्देवान् प्रीणन् रुचिरया गिरा। ब्रह्मोवाच मानसा मे सुतायुष्मत् पूर्वजाः सनकादयः चेरुर्विहाय सा लोकां लोकेषु विगतस्पृहाः। त एकदा भगवतो वैकुण्ठस्यामलात्मनः ययुर्वैकुण्ठनिलयं सर्वलोकनमस्कृतं वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयः ये निमित्तनिमित्तेन धर्मेणाराधयन् हरिं। यत्र चाद्यपुमानास्ते भगवान् शब्दगोचरः सत्वं विष्टभ्य विरजं स्वानां नो मृडयन् वृषः। यत्र नैश्रेयसं नाम वनं कामदुघैर्द्रुमैः सर्वर्तु श्रीभिर्विभ्राजत् कैवल्यमिव मूर्तिमत्। वैमानिकाः सललनाश्चरितानि यत्र गायन्ति लोकशमलक्षपणानि भर्तुः। अन्तर्जलेनु विकसन्मधुमाधवीनां गन्धेन खण्डितधियोऽप्यनिलं क्षिपन्तः। पारावतान्यभृतसारसचक्रवाकदात्यूह हंसशुकतित्तिरिबर्हिणां यः कोलाहलो विरमते चिरमात्रमुच्चैः भृङ्गाधिपे हरिकथामिव गायमाने। मन्दारकुन्दकुरबोत्पलचम्पकार्णपुन्नाग नागबकुलाम्बुजपारिजाताः गन्धेर्चिते तुलसिकाभरणेन तस्य यस्मिंस्तपः सुमनसो बहुमानयन्ति। यत्सङ्कुलं हरिपदानतिमात्रदृष्टैः वैदूर्यमारकतहेममयैर्विमानैः येषां बृहत्कटितटाः स्मितशोभिमुख्यः कृष्णात्मनां नरज आदधुः उत्स्मयाद्यैः। श्रीरूपिणी क्वणयती चरणारविन्दं लीलाम्बुजेन हरिसद्मनिमुक्तदोषा संलक्ष्यते स्फटिककुड्य उपेतहेम्नि सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः। वापीषु विद्रुमतटास्वमलामृताप्सु प्रेष्यान्विता निजवने तुलसीभिरीशम् अभ्यर्चति स्वलकमुन्नसमीक्ष्य वक्त्रम् उच्छेषितं भगवतेत्यमताङ्गयच्छ्रीः। यन्न व्रजन्त्यघभिधो रचनानुवादात् शृण्वन्ति येऽन्यविषयाः कुकथामतिघ्नीः। यास्तु श्रुता हतभगैर्नृभिरात्तसाराः तांस्तान् क्षिपन्त्यशरणेषु तमः सुहन्त। येऽभ्यर्थितामपि च नो नृगतिं प्रपन्ना ज्ञानं च तत्त्वविषयं सह धर्म यत्र नाराधनं भगवतो वितरन्त्यमुष्य सम्मोहिता विततया बतमायया ते। यच्च व्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः। भर्तुर्मिथः सुयशस कथनानुरागवैक्लव्यबाष्पकलया पुलकीकृताङ्गाः
तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यं दिव्यं विचित्रविबुधाग्र्यविमानशोचिः आपुः परां मुदमपूर्वमुपेत्य योगमायाबलेन मुनयस्तदथो विकुण्ठं तस्मिन्नतीत्य मुनयः षडसज्जमानाः कक्षासमानवयसावथ सप्तमायां देवावचक्षतगृहीतगदौपरार्ध्य केयूरकुण्डलकिरीटविटङ्कवेषौ मत्तद्विरेफवनमालिकया निवीतौ विन्यस्तयासितचतुष्टयबाहुमध्ये वक्त्रं भ्रुवाकुटिलया स्फुटनिर्गमाभ्यां रक्ते क्षणेन समनाग्रभसं दधानौ द्वार्येतयोर्निविविशुर्मिषतोरपृष्ट्वा पूर्वा यथा पुरटवज्रकपाटिकायाः सर्वत्र ते विषमया मुनयः स्वदृष्ट्या ये सञ्चरन्त्यविहता विगताभिशङ्काः तान् वीक्ष्य वातरशनांश्चतुरकुमारान् वृद्धान् दशार्धवयसो विदितात्मतत्त्वान् वेत्रेण चास्खलयतामतदर्हणांस्तौ तेजो विहस्य भगवत्प्रतिकूलशीलौ ताभ्यां मिषत्स्वनिमिषेषु निषिध्यमानाः स्वर्हत्तमा ह्यपि हरेः प्रतिहारपाभ्याम् ऊचुः सुहृत्तमधिदृक्षितभङ्गयीषत्कामानुजेन सहसा त उपप्लुताक्षाः मुनय ऊचुः को वामिहैत्य भगवत्परिचर्ययोच्चैः तद्धर्मिणां निवसतां विषमस्वभावः तस्मिन् प्रशान्तपुरुषे गतविग्रहे वां को वात्मवत्कुहकयोः परिशङ्कनीयः न ह्यन्तरं भगवतीह समस्तकुक्षावात्मानमात्मनि नभो नभसीव धीराः पश्यन्ति यत्र युवयोः सुरलिङ्गिनो किं व्युत्पादितं ह्युदरभेदि भयं यतोऽस्य तद्वाममुष्य परमस्य विकुण्ठभर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्दधीभ्याम् लोकानितो व्रजतमन्तरभावदृष्ट्या पापीयसस्त्रय इमे रिपवोऽस्य यत्र तेषामितीरितमुभाववधार्य घोरम् तं ब्रह्मदण्डमणिवारणमस्त्रपूगैः सद्यो हरेरनुचरावुरुबिभ्यतस्तत् पादग्रहावपततामतिकातरेण भूयादघोनि भगवद्भिरकारिदण्डो योनौ हरेत सुरहेळनमप्यशेषं मा वोऽनुतापकलया भगवत्स्मृतिघ्नो मोहो भवेदिह तु नौ व्रजतोरधोधः एवं तदैव भगवानरविन्दनाभः स्वानां विबुध्य सदतिक्रममार्यहृद्यः तस्मिन् ययौ परमहंसमहामुनीनाम् अन्वेषणीयचरणौ चलयन् सहश्रीः तं त्वागतं प्रतिहृतौपयिकं स्वपुंभिः ते चक्षताक्षविषयं स्वसमाधिभाग्यं हंसश्रियोर्व्यजनयो शिववायुलोलच्छुभ्रातपत्र शशिकेसरशीकराम्बुम् कृत्स्नप्रसादसुमुखं स्पृहणीयधाम स्नेहावलोककलया हृदि संस्पृशन्तं श्यामे पृथावुरसि शोभितया श्रिया स्वश्चूडामणिं सुभगयन्तमिवात्मधृष्ण्यम् पीतांशुके पृथुनितम्बिनि विस्फुरन्त्या काञ्च्यालिभिर्विरुतया वनमालया च वल्गुप्रकोष्ठवलयं विनतासुतांसे
विन्यस्तहस्तमितरेण धुनानमब्जं विद्युत्क्षिपन्मकरकुण्डलमण्डनार्हगण्डस्थलोन्नसमुखं मणिमत्किरीटं दोर्दण्डषण्डविवरे हरता परार्ध्यहारेण कन्धरगतेन च कौस्तुभेन अत्रोपसृष्टमिति चोत्स्मितमिन्दिरायाः स्वानां धिया विरचितं बहुसौष्ठवाढ्यं मह्यं भवस्य भवतां च भजन्तमङ्गं नेमुर्निरीक्ष्य न वितृप्तदृशो मुदाकैः तस्यारविन्दनयनस्य पदारविन्दकिञ्जल्क मिश्रतुलसीमकरन्दवायुः अन्तर्गतस्वविवरेण चकार तेषां संक्षोभमक्षरजुषामपि चित्ततन्वोः ते वा अमुष्यवदनासितपद्मकोशमुद्वीक्ष्य सुन्दरतराधरकुन्दहासं लब्धाशिषः पुनरवेक्ष्य तदीयमङ्घ्रिद्वन्द्वं नखारुणमनिश्रयणं निदध्युः पुंसां गतिं मृगयतामिह योगमार्गैः ध्यानास्पदं बहुमतं नयनाभिरामं पौंस्नं वपुर्दर्शयानम् अनन्यसिद्धैः औत्पत्तिकैः समगृणन् युतमष्टभोगैः कुमारा ऊचुः योऽन्तर्हितो हृदि गतोऽपि दुरात्मनां त्वं सोऽद्यैव नो नयनमूलमनन्तराद्धः यर्ह्येव कर्णविवरेण गुहां गतो नः पित्राणुवर्णितरः भवदुद्भवेन तं त्वां विदाम भगवन् परमात्मतत्त्वं सत्त्वेन सम्प्रतिरतिं रचयन्तमेषां यत्तेऽनुतापविदितैर्दृढभक्तियोगैः उद्ग्रन्थयो हृदि विदुर्मुनयो विरागाः नात्यन्तिकं विगणयन्त्यपि ते प्रसादं किन्त्वन्यदर्पितभयं भ्रुव उन्नयैस्ते येङ्गत्वदङ्घ्रिशरणा भवतः कथायाः कीर्तन्यतीर्थयशसः कुशलारसज्ञाः कामं भवस्व वृजिनैर्निरयेषु नस्तात् चेतोलिवद्यदि नुते पदयो रमेत वाचश्च नस्तुलसिवद्यदि तेऽङ्घ्रिशोभाः पूर्येत ते गुणगणैर्यदि कर्णरन्ध्रः प्रादुश्च कर्थयदिदं पुरुहूतरूपं तेनेश निर्वृतिमवापुरलं दृशो नः तस्मायिदं भगवते नमयिद्विधेम यो नात्मनां दुरुदयो भगवान् प्रतीतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे जयविजययोः सनकादिशापो नाम पञ्चदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।